Please subscribe. It is known to be one of the most powerful hymns dedicated to Devi. It is known as Siddhakunjika Stotram. सिद्धकुंजिका स्तोत्रम्। ओम अस्य श्री कुंजिका स्तोत्र मंत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः श्री त्रिगुणात्मिका देवता। ओम ऐं बीजम् ओम ह्रीं शक्तिः ओम क्लीं कीलकम् मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रम् कीलकं न रहस्यकम् न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवि देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहनं वस्यं स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ज्वलहं सं लं शं फट् स्वाहा।